ॐ कवचारहं ॐ नेत्रत्रयाय औषधो महाहस्त्राय खड्गो ॐ भूर्भुवस्सर्वविद्भन्तः ॐ रक्ताम्भोहिमपोलतोषधर्मचन्द्रोधानास्कृवादनेन रचितापीन वक्षोर्धाढ्या देवी भालात्मभद्रा भवति सुभगे प्राणसिद्धिः परानः ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रों यं रं गं शं शं सं ॐ शं सं हं सः ह्रीं ॐ हं सः श्रीश्यामला देवता प्राणाः इह प्राणाः ॐ ऐं ह्रीं श्रीं हं ह्रीं ह्रों यं रं लं वं शं शं सं हं ॐ शं सं ह्रीं ॐ सः श्रीश्यामला देवता मम जीवहि स्थितः ॐ ऐं ह्रीं श्रीं हं ह्रीं क्रों यं रं लं वं शं शं सं ॐ शं सं सः ह्रीं ॐ सः